न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैवं न भविष्यामः सर्वे वयमतः परम्। न तु एव अहं जातु न आसं न त्वं न इमे जनाधिपाः न च एव न भविष्यामः सर्वे वयम् अतः परम्। न त्वेवाहं जातु नासं न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः न चैव न भविष्यामः सर्वे वयमतः परम्। सर्वे वयमतः परम्। न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। न चैव न भविष्यामः सर्वे वयमतः परम्। न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्।